अथ चण्डीकवचम् ओ श्रीगणेशाय नमः श्रीसरस्वत्यै नमः श्रीगुरुभ्यो नमः श्रीकुलदेवतायै नमः अविघ्नमस्तु नारायणाय नमः ॐ नारायणरोत्तमाय नमः ॐ सरस्वतीदेव्यै नमः ॐ वेदव्यासाय नमः अस्य श्रीचीकवचस्य ब्रह्मा ऋषिः अनुष्टुप्छन्दः श्रीचामुण्डादेवता अङ्गन्यासोक्तमातरो बीजं दिग्बन्धदेवतास्तत्त्वं श्रीजगदम्बा प्रीत्यर्थे सप्तशतीपाठाङ्गजपे विनियोगः ॐ नमश्चण्डिकायै ओ यद्गुह्यं परमं लोके सर्वरक्षाकरं नृणां यन्द कस्यचिदाख्यातं तन्मे ब्रूहि पितामहा ब्रह्मोवाच अस्ति गुह्यतमं विप्र सर्वभूतोपकारकम् देव्यास्तु कवचं पुण्यं तच्छृणुष्व महामुने प्रथमं शैलपुत्रीति द्वितीयं ब्रह्मचारिणी तृतीयं चन्द्रघण्टेति कूष्माण्डेति चतुर्थकम् पञ्चमं स्कन्दमातेति षष्ठं कात्यायनीति च सप्तमं कालरात्रिश्च महागौरीति चाष्टमं नवमं सिद्धिदात्री च नवदुर्गाः प्रकीर्तिताः उक्तान्येतानि नामानि ब्रह्मणैव महात्मना अग्निना दह्यमानस्तु शत्रुमध्ये गतोरणे ृषमे दुर्घमे चैव भयार्ता शरणं गता नतेषाम जायते किञ्चित शुभं रणसंकटे नापदं तस्य पश्यामि शोक दुःख भयम् नहि येस्तु भक्त्या स्मृतानो नम्तेषां सिद्धि प्र जायते प्रेतसंस्था तु तो चामुण्डा वाराही महिषासना ऐन्द्री गजसमहारोढा विष्णुवे गरुडासना माहेश्वरी वृषारोढा कोमारीशिखिवाहना ब्राह्मी हंससमारूढा सर्वाभरणभूषिता नानाभरणशोभाढ्या नानारत्नोपशोभिताः दृश्यन्ते रथमारूढा देव्यः क्रोधसमाकुलाः शङ्खं चक्रं गतां शक्तिं हलं च मुसलायुधं खेटकं तोमरं चैव परशुं च कुन्तायुधं त्रिशूलं च शाङ्कमायुधमुत्तमम् दैत्यानां देहनाशाय दे भक्तानामभयाय च धारयन्त्यायुधा नित्थं देवानां च हिताय वै महाबले महोत्साहे महाभयविनाशिनि त्राहि त्राहिमां देवि दुष्प्रेक्षे शत्रूणां भयवर्धिनि प्राच्यां रक्षतु मामैन्द्री आग्नेयामग्निदेवता दक्षिणेव तु वाराही नैऋत्यां खड्गधारिणी प्रतीच्यां वारुणी द्वायव्यां मृगवाहिनी उदीच्यां रक्षकोपेरि ईशान्यां शूलधारिणी ऊर्ध्वं ब्रह्माणि मे रक्षे तधस्ताद्वैष्णवी तथा एवं दश दिशो रक्षेच्चामुण्डा शववाहना जया मे चाग्रतस्थातु विजयास्थातु पृष्ठतः अजिता वामपार्श्वे तु दक्षिणे चापराजिता शिखां मे ज्योतिनी रक्षेतु मामूर्ध्नि व्यवस्थिता मालाधरी ललाटे च भ्रुवौ रक्षे यशस्विनी त्रिनेत्रा च भ्रुवोर्मध्ये यमघण्टा च नासिके शङ्खिनी चक्षुषोर्मध्ये कपोलौ कालिका रक्षेर्कर्णमूले तु शाङ्करी नासिकायां सुगन्धा च उत्तरोष्ठे च चर्चिका अधरे चामृतकला जिह्वायां च चा सरस्वती दन्तान् द्रक्षतु कोमारी कण्ठमध्ये तु चण्डिका घण्टिकां चित्रघण्टा च महामाया च तालुके कामाक्षी चिबुकं रक्षे वाचं मे सर्वमङ्गला ग्रीवायां भद्रकारी च पृष्ठवंशेधनुर्धरी नीलग्रीवा बहिः कण्ठे नलिकां नलकोपरी खड्गधारिण्युभौस्कन्धोपाहो मे वज्रधारिणी हस्तयोर्दण्डिनी रक्षेदम्बिकाचाङ्गुलीस्तथा नखाच्छूलेश्वरी रक्षेत् कुक्षौ रक्षेन्नलेश्वरी स्तनौ रक्षेन्महालक्ष्मीर्मलशोकविनाशिनी हृदयं ललिता देवी उदरं शूलधारिणी नाभौ च कामिनी रक्षेद्गुह्यं गुह्येश्वरी तथा कट्यां भगवती रक्षेज्जानुनी विन्ध्यवासिनी भूतनाथा च मेढ्रम् एवो रोमहिषवायिनी जङ्खे महाबला प्रोक्ता सर्वकामप्रदायिनी गुल्फयो नारसिंही च जा पादौ जामित तेजसी श्रीर रक्षेत्पादार्थस्थलवासिनी नखातुं स्ट्राः कराली च केषांश्चैवोर्ध्वकेशिनी रोमकूपेषु कौपेरी त्वचं तथा रक्तमज्जावसा मांसान्यस्थिमेधांसि पार्वती अन्त्राणि कालरात्रिश्च पित्तञ्च मुकुटेश्वरी पद्मावती पद्मकोशे कफे चूडामणिस्तथा ज्वालामुखी भेद्या सर्वसन्धिषु शुक्रं ब्रह्माणि मे रक्षेच्छायां क्षेत्रेश्वरी तथा अहङ्कारं मनोबुद्धिं रक्ष मे धर्मचारिणी प्राणापादो तथा व्यानं समानो दानमेव च यशः कीर्तिं च लक्ष्मीं च सदा रक्षत वैष्णवी गोत्रमिन्द्राणि मे रक्षेत् पशून्मे रक्ष चण्डिके पुत्रान् रक्षेन्महालक्ष्मीर्भार्यां रक्षतु भैरवी मार्गं क्षेमकरी रक्षेद्विजया सर्वतस्थिता रक्षाहीनं तु यतस्थानं वर्जितं कवचेन तु तत्सर्वं रक्षमेते विजयन्ती पापनाशिनि पदमेकं न गच्छेत्तु यदीच्छेच्छुभमात्मनः कवचेनावृतो नित्यं यत्र यत्राधिगच्छति तत्र तत्रार्थलाभश्च विजयः सार्वकामिकः यं यं कामयते कामं तं तं प्राप्नोति निश्चितं परमैश्वर्यमतुलं प्राप्स्यते भूतले पुमान् निर्भयो जायते मर्त्यःसङ्ग्रामेष्वपराजितः त्रैलोक्ये तु भवेत् पूज्यः कवचेनावृतः पुमान् इदं तु देव्याः कवचं देवानामपि दुर्लभम् यः पठेत् प्रयतो नित्यं त्रिसन्ध्यं श्रद्धयान्वितः दैवीकला भवेत् तस्य त्रैलोक्येऽप्यपराजितः जी जीवेद्वर्षशतं साग्रमपमृत्युविवर्जितः जी नश्यन्ति व्याधयः सर्वे लूता विस्फोटकादयः स्थावरं जङ्गमं वापि कृत्रिमं चापि यद्वृषम् आभिचाराणि सर्वाणि मन्त्रयन्त्राणि भूतले भूचराः खेचराश्चैवजलजाश्चोपदेशिकाः सहजाः कुलजामाला शाकिनी डाकिनी तथा अन्तरिक्षचराघोरा डाकिन्यश्च महाबलाः गृहभूतपिशाचाश्चा यक्षगन्धर्वराक्षसा ब्रह्मराक्षसवेतालाः कूष्माण्डाभैरवादयः नश्यन्ति दर्शनात् तस्य कवचे हृदि संस्थिते मानोन्नतिर्भवेद्राज्ञस्तेजोवृद्धिकरं परं यशसा वर्धते सोऽपि कीर्तिमण्डितभूतले जपेत्सप्तशतीं चेण्डीं कृत्वा तु कवचं पुरा यावद्भूमण्डलं धत्ते सशैलवनकादनं तावत् तिष्ठति मेदिन्यां सन्ततिः पुत्रपौत्रिकी देहान्ते परमं स्थानं यत्सुरैरपि दुर्लभम् प्राप्नोति पुरुषो नित्यं महामाया प्रसादतः स्वस्ति श्रीवाराहपुराणे हरिहरब्रह्मविरचितं श्रीदेव्याः कवचं श्रीजगदम्बार्पणमस्तु